स्टार्ट करें सर। हाँ। स्वभावतोपास्त समस्त दोषान मशेष कल्याण गुणैक राशिम व्यूहांगिनम ब्रह्म परम वरेण्यम ध्यायेम कृष्णम कमलेक्षणम हरिम। राजकीय महाराजाचार्य संस्कृत महाविद्यालयस्य ज्योतिष विभागस्य शास्त्रीय आचार्य छात्राणां कृते ताजिक नीलकंठी मतेन वर्षफले षोडश योगाः इति विषयमधिकृत्य वक्तुमिच्छामि। प्रागिकबालो पर ईसराफः नक्तं ततस्याद्यमया मणाउ कम्बूलतो गैरिकबूलमुक्तम् खल्लासरं रद्दमथो दुपाली कुत्थं च दुत्थोत्थदिवीरनामा तम्बीरकुत्थौ दुर्भश्च योगाः स्युः षोडशैषां कथयामि लक्ष्मः। षोडश योगाः जन्मकुण्डल्यां वर्षकुण्डल्यां मासकुण्डल्याञ्च अग्राङ्किताः षोडश योगाः दृश्यन्ते। तेषां क्रमशः कुत्थयोगः दुरुयोगः आदौ इतः पूर्वम् इक्कवालयोगः इन्दुवारयोगः इत्थशालयोगः ईसराफयोगः नक्तयोगः यमयायोगः मणौयोगः कम्बूलयोगः गैरिकम्बूलयोगः खल्लासरयोगः रद्दयोगः दुफालियोगः तम्बीरयोगः दुत्थोथ तम्बीरयोगः अन्ते कुत्थयोगः दुरुयोगश्च। ग्रहाणाम् इत्थशालादियोगान् द्रष्टुं ग्रहाणाम् अंशाः दृश्यन्ते। यथा सूर्यस्य 15 अंशाः, चन्द्रस्य 12, भौमस्य 8, बुधस्य 7, शुक्रस्य 7, गुरोः 9, शने 9, राहु 19। ग्रहस्य गति कियती इति सर्वप्रथमं द्रष्टव्या। ग्रह शीघ्रं चलेत् चेत् तर्हि शीघ्रगामी भवति, तथा च मंदं चलेत् चेत् तर्हि मंदगामी भवति। शीघ्रग्रह मंदग्रहश्चोभौ परस्परं दीप्तांशा द्रष्टौ गृह्णीतः। तेन हि इत्थशालादयो योगा निर्मिताः दृश्यन्ते। ग्रहा परस्परं तृतीयैकादश भावयोः भवेयुस्तर्हि मित्रदृष्ट्या एकपादं पश्यन्ति। चतुर्थ दशम भावयोः भवेयुस्तर्हि शत्रुदृष्ट्या पादद्वयं पश्यन्ति। पंचम नवम भावयोः भवेयुस्तर्हि मित्रदृष्ट्या पादत्रयं पश्यन्ति। तथा च प्रथम सप्तम भावयोः भवेयुस्तर्हि शत्रुदृष्ट्या पादचतुष्टयम् अर्थार्थ पूर्ण रूपेण पश्यन्ति। सर्वप्रथमं श्लोकानुसारेण इक्कवालयोगः कस्याञ्चित् अस्य सिद्धान्तं वर्तते, आचार्येण भणितं। चेत्कण्टके पणफरे च खगा समस्ता स्यादिक्कवाल इति राज्य सुखाप्ति हेतु आपोक्लिमे यदि खगा सकिलेन्दुवारो न स्याच्छुभः क्वचन ताजिक शास्त्र गीतः। कस्याञ्चित् कुण्डल्यां केन्द्रे पणफर भावे च सर्वे ग्रहा केचन ग्रहा वा स्थिता भवेयुः। तथा च तृतीय षट् नव द्वादश भावाः रिक्ताः भवेयुस्तर्हि इक्कवालयोगो भवति। अस्मिन् कुण्डल्यां राज्य लाभकारक योगोऽस्ति, अरिष्ट योगस्य नाशोऽस्ति, तथा च सुखमस्ति।
तदनन्तरम् इन्दुवारयोगः। कस्याञ्चित् कुण्डल्याम् आपोक्लिम अर्थात तृतीय षट् नव द्वादश भावेषु सर्वे ग्रहा भवेयुः अथवा तेषु केचन ग्रहा भवेयुः तर्हि इन्दुवार योगो भवति। अयम् अशुभं फलं ददाति। एतदनन्तरम् इत्थशालयोगः। इत्थशालयोगस्य अपरनामः मुथशिलयोगः। शीघ्रोल्पभागैर्घनभागमन्दे ग्रस्थे निजं ते न उपाददीत। यादित्थशालो यमथो विलिप्ता लिप्तार्धहीनो यदि पूर्णमेतत्। शीघ्रो यदा भान्त्यलवस्थितः सन् मन्देग्रभस्ते न दधाति तेज। स्यादित्थशालो यमथैष शीघ्रो दीप्तांशकांशैरिह मन्दपृष्ठे। तदा भविष्यद् गणनीयमित्थ शालं त्रिदैवं मुथशीलमाहु। लग्नेश कार्याधिपयोर्यथैष योगस्तथा कार्यमुशन्ति सन्त। इत्थशाल योगः द्वाभ्यां ग्रहाभ्यां निर्मितो भवति। इत्थशाल योगः द्वाभ्यां ग्रहाभ्यां निर्मितो भवति। द्वयोः ग्रहयोः शीघ्रगामिनो ग्रहस्य अल्पांशाः स्युः मंदगतिगामिनो ग्रहस्य च अधिकांशाः स्युः। तथा च उभौ परस्परं स्वद्रष्टौ गृह्णीतश्चेत् तर्हि इत्थशाल योगो भवति। अयं त्रिविधो भवति। वर्तमान इत्थशालः लग्नेश कार्याधिपतत्सहाया यत्र स्युरस्मिन् पति सौम्य दृष्ट। तदा बलाढ्यं कथयन्ति योगं विशेषतः स्नेहदृशापि सन्त। स्वर्क्षादिसत्स्थानगतः शुभैश्चेद्युतोक्षितो भूद्भविताथवास्ते। तदा शुभं प्रागभवत् सुपूर्णमग्रे भविष्यत्यथ वर्तते च। व्यत्यस्ततस्माद् विपरीत भावे ठेष्ठर्क्षतोऽन्यष्ट गृहं प्रपन्ना। अभुच्छुभं प्रागशुभं त्विदानीं संयातु कामेन च भाविवाच्यम्। सर्वप्रथमं वर्तमान इत्थशाल योगः। अस्मिन् लग्नेशः कार्येशश्चेत्यनयो ग्रहयो इत्थशाल योगो भवति। तर्हि कार्यसिद्धिर्भवति। यतो हि पृष्ठा मानवोऽस्ति जन्म वर्ष मासकुण्डलिवदेव वर्षकुण्डल्यमपि निर्मीयते। राज्यप्राप्तेः प्रश्ने लग्न दशम भावयोः स्वामी ग्रह कुण्डल्यां स्थितः क्रियते। ग्रहाणाम् अंशाः गणितेन निष्कास्यन्ते। ग्रह स्पष्ट चक्रं निर्मीयते। अस्यां कुण्डल्यां वृश्चिक राशेः लग्नोऽस्ति तस्य स्वामी भौमः षोडश अंशेषु लग्नेऽस्ति। द्वादश भावस्य स्वामी दश अंशेषु दशम भावे अस्ति। एतौ परस्परं पश्यन्तौ स्तः। सूर्य शीघ्रगामी अस्ति, भौमश्च मंदगामी वर्तते। शीघ्रगामी सूर्यः स्वस्य दश अंशेभ्यः आरभ्य स्वदीप्तांशायाः पंचदशांश पर्यन्तम् अग्रे चलायमानं मंदग्रहं द्रष्टुं शक्नोति। यतो हि भौमस्य षोडश अंशाः उपर्युक्तेषु पंचविंश अंशेषु समाहिता जायन्ते। तथैव मंद भौमग्रह स्वस्य षोडश अंशेभ्यः आरभ्य स्वदीप्तांशायाः अष्ट अंश पर्यन्तं पृष्ठे भवेत् तर्हि शीघ्रं सूर्यं स्वाभ्यन्तरे समाहितुं कर्तुं शक्नोति। अतः भौमोऽपि सूर्यं स्वदीप्तांशायां समाहितं करोति। अयं वर्तमानः इत्थशाल योगः भवति। संपूर्ण इत्थशाल योगः
प्रश्नः मया स्त्री कदा प्राप्स्यते? प्रश्नेस्मिन् कर्कलग्नस्य स्वामी चन्द्रः वृषराशौ द्वौ अंशयोः अष्टादशकलानां चैकादशे भावेऽस्ति। तथा च स्त्रीभावस्य स्वामी शनि वृश्चिकराशौ द्वावेव अंशयोः पंचदशकलानां च पंचमे भावे वर्तते। द्वयोः पारस्परिकी दृष्टि वर्तते। अनयोः चन्द्रः शीघ्रगामी वर्तते तथा च शनिः मंदगामी वर्तते। अनयोः एकस्याः कलायाः अन्तरमस्ति। अनयोः चन्द्रः शनेः अल्पो वर्तते। अतोऽयं सम्पूर्णः इत्थशालयोगोऽस्ति। मह्यं लाभो भविष्यति न वा? प्रश्नेस्मिन् लग्नेशः शुक्रः शीघ्रग्रह कुंभराशौ अन्तिमांशेषु सप्तविंशत्यंशेषु वर्तते। लाभेशः गुरुः मंदग्रह मीनराशौ तृतीय अंशेषु वर्तते। अनयोः केवलं 6 अंशानाम् अन्तरमस्ति। अनयोः मंदग्रह पृष्ठभागात् शीघ्रग्रह च अग्रभागात् परस्परं दीप्तांशायां गृह्णीतः। अनयोः अन्तरं न्यूनमस्ति अर्थात् लाभो मिलिष्यति। एतदनन्तरं भविष्य इत्थशालः। इत्थशालयोगे शीघ्रग्रहं दीप्तांशायाम् आनेतुं केवलं मंदग्रहम् अंशं न्यूनीकुर्यात् तथा च मंदग्रहं दीप्तांशायाम् आनेतुं शीघ्रग्रहम् एकम् अंशं शेषं कुर्यात् तथा तदा भविष्यः इत्थशालयोगो भवति। भविष्य इत्थशालयोगः अस्मिन् कुण्डल्यां स्त्रीलाभ कुण्डल्यां शुक्रग्रह शीघ्रग्रह भौमश्च मंदग्रहो वर्तते। भाग्यसिद्धि कुण्डल्यां भौमः शीघ्रग्रह गुरुश्च मंदग्रहो वर्तते। अनयोः कुण्डल्योः लग्नेशः कार्येशश्चोभौ परस्परं दीप्तांशाम् आनेतुम् एकांशस्य अंशद्वयस्य वा अन्तरम् अस्ति। यदा उभौ परस्परं दीप्तांशां निश्यतः तदैव कार्यसिद्धिर्भविष्यति। इत्थशालयोगे मंदग्रह वक्रगतेः भवेत् तर्हि तु किंचिदपि कष्टं नास्ति। परं शीघ्रग्रह वक्रगते भवेत् तर्हि इत्थशालयोगः निष्फलो भवति। यतो हि तौ द्वे दीप्तांशे गन्तुं न शक्नुतः। यदा लग्नेशस्य कार्येशेन सह इत्थशालयोगो भवेत् तदैव कार्यसिद्धे भवति। यदा वर्तमानः इत्थशालयोगो भवेत् तदा कार्यसिद्धिर्भवति। संपूर्ण इत्थशालयोगो भवेत् तदा कार्यसिद्धिर्भवति। तथा च भविष्य इत्थशालयोगो भवेत् तदापि कार्यसिद्धिर्भवति। लग्नेश कार्येशौ तन्मित्रग्रहाश्च यस्मिन् राशौ भवेत् तदा च सः राशिः स्वस्वामिनः शुभग्रहेण युतो दृष्टो वा भवेत् तर्हि बली इत्थशालयोगो भवति। लग्नेश कार्येषु उच्चस्थाने स्वराशौ स्वहद्दायां द्रेष्काणे नवांशे शुभग्रहेण युतो दृष्टो वा भूतकाले भवेताम् तथा च वर्तमाने न भवेताम् तर्हि भूतकाले एव शुभफलं पूर्णं जातमस्ति। शुभग्रहस्य युतिः दृष्टिर्वा भविष्ये संभाव्यमाना भवेत् चेत् तर्हि शुभफलं भविष्ये एव मिलति। शुभग्रहस्य युति दृष्टिर्वा वर्तमाने एव वर्तते चेत् तर्हि शुभफलं वर्तमानस्य मिलिष्यति। अत्र विपरीता स्थिति भवेत् तर्हि विपरीतं फलं भवति। उपर्युक्तासु कुण्डलीषु
प्रथमायां कुंडल्यां लग्नेश कार्येषु उच्चस्थौ स्तः तयोः उपरि शुभग्रहस्य दृष्टि युतिर्वा अस्ति युतिर्वा नास्ति परं पूर्वमासीत्। द्वितीयायां कुंडल्यां लग्नेशः कार्येशश्च उच्चस्थौ स्तः तथा च वर्तमाने शुभग्रहेण युतौ दृष्टौ वा स्तः। तृतीयायां कुंडल्यामपि लग्नेश कार्येषु उच्चस्थौ स्तः तथा च भविष्ये अनयोः शुभग्रहस्य युतिः दृष्टिर्वा भविष्यति। चतुर्थ्यां कुंडल्यां लग्नेश कार्येषु नीचस्थौ स्तः अनयोः पापग्रहस्य युति दृष्टिर्वा पूर्वमासीत्। पंचम्यां कुंडल्यां लग्नेश कार्येषु नीचस्थौ स्तः वर्तमाने इमौ पापग्रहेण युतौ दृष्टौ वा स्तः। षष्ट्यां कुंडल्यां लग्नेश कार्येषु पूर्वं मित्रग्रहस्य राशौ आस्तां परमधुना शत्रुग्रहस्य राशौ स्थितौ स्तः। सप्तम्यां कुंडल्यां लग्नेश कार्येषु वर्तमाने मित्रराशौ स्तः परं किंचित् कालानन्तरं शत्रुराशिम् आगमिष्यतः। फलदानस्य कालः इत्थशालयोगस्य फलं कदा मिलिष्यति? इत्थशालयोगस्य फलं कदा मिलिष्यति इति ज्ञातुं लग्नेशस्य कार्येशस्य च इत्थशालयोगो भवेत् तदा लग्नेश कार्येशयोः अंशानाम् अन्तरं प्राप्तव्यम्। यदन्तरं प्राप्तं स्यात् तदा तस्य 12 गुणेन यावन्ति दिनानि प्राप्तानि स्युः तावत्सु दिवसेषु कार्यसिद्धिर्भवति। उपर्युक्ते इत्थशालयोगोदाहरणे मंदग्रहस्य 18 अंशेभ्यः शीघ्रग्रहस्य सूर्यस्य 10 अंशान् न्यूनीकरणेन 6 अंशाः अवशिष्टाः। तेषां 12 अंशैः गुणनेन 270 अंशाः भवन्ति। अर्थात् 270 दिनेषु कार्यसिद्धिर्भविष्यति। यत्र तत्र अंशः इत्थशाल कथनीयश्चेत् तत्र तत्र 2 ग्रहो दीप्तांशायाम् अथवा शीघ्र ग्रह अंशांशेषु मंदग्रहस्य अधिकांशेषु आगच्छेतां तदौ चौभौ परस्परं नियमानुसारं दीप्तांशायां गृह्णीतां तदा अंशः इत्थशालयोगः कथ्यते। विना दृष्टिम् अंशः इत्थशालयोगः फलं न ददाति। अतः अंश इत्थशाल कारक ग्रहाणां परस्परं दृष्टिर्भवितव्या। तदनन्तरं तीसरापयोगः। शीघ्रो यदा मंदगते रथैक मप्यंशमभ्येति तथे तदेसराफ कार्यक्षयो मुसरिफे खलोत्थे सौम्ये न हिल्लाजमते न चिन्त्यम्। अयं योगः मुसरीफ योगोप्युच्यते। अयम् इत्थशालयोगाद् विपरीत स्थितौ निर्मितो भवति। अस्मिन् शीघ्रग्रहस्य अधिकाः अंशाः तथा च मंदग्रहस्य अल्पाः अंशाः भवन्ति। मंदग्रहस्य अंशेभ्यः शीघ्रग्रहस्य एकोऽपि अंशोऽधिको भवेत् चेत् तर्हि ईसरापयोगो भवति। तथा च न्यूनो भवेत् चेत् तर्हि कार्यस्य हानिर्भवति। उभौ शुभग्रहो भवेतां चेत् तर्हि कार्यहानिर्न भवति। परं कश्चन आचार्यैः योगोऽयं हानिकारक योग एव मन्यते। योगोऽयं हानिकारक योग एव मन्यते। अत्र शुभग्रहो भवेत् पापग्रहो वा। उदाहरणं स्त्री प्राप्ते प्रश्नः। उपर्युक्ते प्रश्ने सप्तमे भावे सप्तमेश बुध शीघ्रग्रह स्थितोऽस्ति
लग्ने मंदग्रह गुरु स्थितो वर्तते, अस्मात् शीघ्रग्रह बुध एकः अंशः अग्रे गतोस्ति, उभौ परस्परं पश्यतः, अतः अत्र ईसराफ योगो भवति। अयं कालः स्त्री प्राप्ते नास्ति, परं यदा बुधस्य 28 अंशाः भविष्यन्ति तदा अयं बुध गुरोः 12 अंशैः अग्रे गमिष्यति, तदैव च ईसराफ योगः समाप्तो भविष्यति, तथा च तदैव स्त्री प्राप्तिर्भवति। अत्र एकः पापग्रह तथा चैकः शुभग्रहो भवेत् चेत् तर्हि मध्यमं फलं भवति ईसराफ योगस्य। अग्रे नक्त योग विषये आचार्यः प्रतिपादयति। नक्त योगः लग्नेश कार्याधिपयोर्न दृष्टि मिथोथ तन्मध्यगतोऽपि शीघ्र आदाय तेजो यदि पृष्ठ संस्थान्यसेदथान्यत्र हि नक्तमेतत्। उपयुक्तयोः ईसराफ कारकयोः द्वयोः ग्रहेयोः मध्ये एकः तृतीयो ग्रह तयोरपेक्षया शीघ्रो भवेत्। तयोः ग्रहेयोः लग्नेशेन कार्येशेन च सह इत्थशालयोगो भवेत्, तथा च तयोः उपरि दृष्टिर्भवेत्, तर्हि नक्तयोगो भवति। नक्तयोगेऽस्मिन् तृतीयस्य जनस्य साहाय्येन कार्यं भवति। अन्ये विद्वांसः कथयन्ति यत् तृतीय ग्रहस्य दृष्टि लग्नेश कार्येशयोः भवेत्, परमनयोः द्वयोः ग्रहेयोः केवलं मंदग्रहेण तृतीय ग्रहेण च इत्थशालयोगो भवेत्, तथा च शीघ्रग्रहेण सह इत्थशालयोगो न भवेत्, तर्ह्यपि नक्तयोगो भवति। उदाहरणम् नक्तयोगस्योदाहरणम् लीलाभपृच्छात् तनुरस्ति कन्या स्वामी बुधः सिंहगतो दशांशैः सूर्यांशकैर्देव गुरुकलत्रे दृष्टिस्तयोर्नास्ति मिथोऽथ चन्द्रः चापि वृषेचो भयद्रष्टमूर्तिः शीघ्रोष्टभागैरथवा भवांशैः आदाय तेजा बुधतो तदौ यत् जीवाय लाभ परत स्त्रिया स्यात्। नक्तयोगस्योदाहरणे अत्र स्त्री प्राप्तेः विषये कन्या लग्नोऽस्ति। अस्य स्वामी बुधः 12 भावे 12 स्थाने सिंहराशौ 10 अंशेषु वर्तते। गुरुः 7मे भावे मीन राशौ 12 अंशेषु वर्तते। अनयोः ग्रहेयोः इत्थशालयोगो वर्तते, परं दृष्टिर्नास्ति। आभ्यां बुध गुरुभ्यां शीघ्रग्रह चंद्रग्रह द्वयोः ग्रहेयोः मध्ये उभौ पश्यन् चतुर्थे नवमे वा भावे स्थितोऽस्ति। चतुर्थे भावे चंद्रमसः 8 अंशाः सन्ति। अन्यस्य कस्यचित् विदुषः मतानुसारं नवमे भावे चंद्रमसः 11 अंशाः सन्ति। अनयोरनुसारमत्र नक्तयोगः उत्पन्नो भवति। चंद्रमसः नवमे भावे 11 अंशाः सन्ति, तथा चास्य गुरुणा सह अंश इत्थशालयोगः दृष्टि इत्थशालयोगो वा वर्तते, परं बुधेन सह ईसराफ योगो वर्तते। यतो हि बुधस्य 10 अंशेभ्यः चंद्रमसः अंशाः अधिकाः 11 सन्ति, दृष्टिरपि वर्तते। अतः नक्तयोगोऽस्ति। चंद्रः बुधस्य तेजो गृहीत्वा
यदा गुरोः अंशानुसारम् अंशेषु चंद्रम प्राप्स्यति तदा गुरुं तृतीयस्य साहाय्येन स्त्रीलाभो भविष्यति। नक्तयोगादनन्तरं यमययोगः। अंतस्थितो मंदगतेस्तु पश्येत् दीप्तांशकैर्द्वावथ शीघ्रतस्तु नीत्वा महो यच्छति मंदगाय कार्यस्य सिद्ध्यै यमय प्रदिष्टः। यथा नक्तयोगो निर्मितो भवति तथैव यमय योगोपि निर्मितो भवति। अनयोरन्तरम् इदमस्ति यत् लग्नेश कार्येशयोः मध्ये मंदग्रह आगच्छेत्। अयं तृतीय मंदग्रह लग्नेश कार्येशाभ्यां सह अंशै द्रष्टौ च इत्थशाल योगं कुर्यात्। परम लग्नेश कार्येशयोः कार्येशौ परस्परं न पश्यत। अतोयं तृतीयो ग्रह तत्समात् शीघ्रग्रहात् तेजो गृहीत्वा मंदग्रहं बलीकरोति अर्थात कार्य सिद्धिकारको यमय योगो निर्मितो भवति। उदाहरणं राज्याप्ति प्रच्छा तुललग्ननाथो मेषे स्थितस्त्वष्टिलवैर्वृषस्थः चंद्रो रसांशैर्यदि राज्यनाथो दृष्टिस्तयोर्नास्ति गुरुस्तु मंदः दिगंशकैकर्कगतस्तु पश्यन्नुभो महो दीप्तलवैः सचान्द्रम् ददौ सितायैति पदस्य लाभो मात्येन भावीति विमृश्य वाच्यम्। राज्य प्राप्ते प्रश्ने तुलालग्नोऽस्ति। अस्य स्वामी शुक्रः मेषराशौ सप्तमे भावे अष्टसु अंशेषु वर्तते तथा च दशमेशः चंद्रः अष्टमे भावे वृषराशौ षट्सु अंशेषु स्थितौस्ति। अनयोः दृष्टि संबंधो नास्ति। परमनयोः मध्ये आभ्याञ्च मंदग्रह गुरुदशानां दश अंशानां कर्कराशौ दशमे भावे स्थितोस्ति। तथा च उपर्युक्ताभ्यां द्वाभ्याम इत्थशाल योगं करोति। अतः शुक्रः बली भविष्यति। अतः कस्यचित् तृतीयस्य जनस्य साहाय्येन राज्य प्राप्तिर्भवति। यमय योगादनन्तरं मणौ योगः। वक्रः शनिर्वा यदि शीघ्रखेटात् पश्चात् पुरस्तिष्ठति तुर्यदृष्ट्वा एकर्क्ष सप्तर्क्ष भुवादृशा वा पश्यन्नथांशैरधिको न केश्चेत् तेजो हरित कार्यपदेत्थशाली स्थितोऽपि पापा वापि मणौ शुभो न। इत्थशाल योगे मंदग्रहेण सह शनि भौमो वा इत्थशाल योगं कुर्यात् तथा च स शत्रुदृष्ट्या पश्येत् तर्हि मणौ योगो भवति। अस्मिन् शीघ्रग्रहेण सह शनि मंगलो वा इत्थशाल योगं ऐस्राफ योगं वा कुर्यात् तथा च स शत्रुदृष्ट्या पश्येत् तर्हि अपि मणौ योगो भवति। अन्येन आचार्येण प्रोक्तमस्ति यत् लग्नेश कार्येशयोः दृष्टि इत्थशाल योगो भवेत् तर्ह्यपि मणौ योगोत्पत्त्या कार्यनाशो जायते। यतो हि शीघ्रग्रहस्य तेजः शनौ मंगले वा पर्वमेव ऋतमस्ति तथा च शत्रुदृष्ट्या नेष्टं कृतमस्ति। स्त्रीलाभस्य विषये कन्या लग्नो वा वर्तते तथा च तस्य स्वामी बुधः
लग्न एवं दश अंशेषु वर्तते। सप्तमेशः गुरुः सप्तमे भावे पंचदश अंशेषु वर्तते। लग्नेशः कार्येशयोः दृष्टि इत्थशालयोगो वर्तते। परमनयोः मध्ये मंगलः दशमे भावे एकादश अंशेषु वर्तते। स शीघ्रग्रहेण बुधेन मंदग्रहेण गुरुणा च इत्थशालयोगं करोति। स बुधं गुरुंच शत्रुदृष्ट्या पश्यति। अतः भौमः बुधं निर्बलीकरोति। अतः स्त्री लाभो न भविष्यति। शीघ्रग्रहेण सह तस्मात् सप्तमे दशमे वा स्थाने भौमः शनिर्वा भवेत् चेत् तर्हि योगोऽयं भवितुं शक्यते। अत्र पुनर्मनौ योगः। स्त्रीलाभप्रच्छा तनुरस्ति कन्यात्रज्ञो दिगंशै स्थितिभिः सुरेज्य कलत्रगखे वनिजो भवांशै पूर्वं बुधो भौमरितस्वतेजा। राज्यात्य प्रच्छा तुल लग्ननाथ कर्कस्य तांशै तिथिभिः दिगंशै वृषे शशि भूपलवै कुजश्च हरन् द्वयोर्भा हरते च राज्यम्। पुनर्मणौ योगः अयं मणौ योगस्य भागोऽस्ति। अस्मिन् लग्नेशः कार्येशयोः इत्थशालयोगो भवेत्। अनयोः एकेन शीघ्रग्रहेण वा सह शनि भौमो वा स्थित्वा लग्नेश कार्येशाभ्यां सह अनयोरपि शीघ्रग्रहेण सह इत्थशालयोग ईसराफयोगो वा भवेत् तर्हि पुनर्मणौ योगो भवति। अस्मिन् शनिः भौमश्च शीघ्रग्रहस्य निर्बलीकुरुतः। उदाहरणं राज्यप्राप्तेः प्रश्ने तुला लग्नोऽस्ति। लग्नेश मंदग्रह शुक्रः कर्कराशौ दशमे भावे पंचदशांशेषु वर्तते। कार्येशः चंद्रः वृषराशौ दशमे भावे पंचदशांशेषु वर्तते। कार्येशः चंद्रः वृषराशौ अष्टमे भावे दशांशेषु वर्तते। अनयोर्दृष्टि इत्थशालयोगोऽस्ति। परं चंद्रमसा सह शनि भौमश्च षोडशुषु अंशेषु वृषराशौ अष्टमे भावे वर्तते। अनयोः शनि भौमो वा लग्नेश कार्येशाभ्यां शुक्रचंद्राभ्यां च सह इत्थशालयोगं करोति। अत्र चंद्र शुक्रौ निर्बलौ भवतः। अतः राज्यप्राप्ते योगो नास्ति। पुनर्मणौ योगानन्तरं तंबूल योगः। लग्नेश कार्ये लग्न कार्ये शयोरित्थ शालेत्रेन्द्वित्थ शालत कंबूलं श्रेष्ठ मध्यादि भेदैर्नानाविधं स्मृतम्। कंबूल योगः लग्नेशः कार्येशश्चोभौ इत्थशालयोगं कुर्याताम्। अभ्यां ग्रहाभ्यां सह चंद्रोपि इत्थशालयोगं कुर्यात् तदा कंबूलयोगो भवति। केचन आचार्याः कथयन्ति यत् लग्नेश कार्येशयोः इत्थशालयोगो भवेत्। परमनयोः सह चंद्रयोगं कुर्यात् तर्हि कंबूलयोगो भवति। परमिदं सर्वमान्यं नास्ति। अस्य कंबूलयोगस्य षोडश भेदाः सन्ति। आदौ उत्तमोत्तमः, उत्तम मध्यमः, उत्तम समः, उत्तमाधमः, मध्यमोत्तमः, मध्यम समः, मध्यम समय, मध्यमाधमः, समोत्तमः, सममध्यमः, समसमः, समाधमः, अधमोत्तमः, अधम मध्यमः, अधम समः, अधमाधमश्चेति। इमे
उपयुक्ताः योगाः लग्नेशेन कार्येशेन चंद्रेण वा अवलोक्यते। उपयुक्ताः योगा लग्नेशेन चंद्र कार्येशेन चंद्रेण वा अवलोक्यन्ते। तत्र प्रथमं योग्रः स्वोच्चस्य स्वराशेर्वा भवेत् तर्हि उत्तमाधिकारी भवति। योग्रः स्वहद्दायां द्रेष्काणे नवांशे त्रैराशिके वा भवेत् तर्हि मध्यमाधिकारो भवति। योग्रः मित्रराशे समराशेर्वा भवेत् तर्हि समाधिकारो भवति। योग्रः स्वशत्रुराशे नीचराशेर्वा भवेत् तर्हि अधमाधिकारो भवति। उत्तमोत्तम कंबूल योगः यदिन्दुः स्वग्रहोच्चस्थ तादृशो लग्न कार्यपौ इत्थशाले कंबूलम तदोत्तमोत्तमोच्यते। यदिन्दु स्वग्रहोच्चस्थ लग्नेशः कार्येशश्च उत्तमाधिकारिणो भवेताम् तथा चोभौ परस्परम् इत्थशालयोगं कुर्यात् एवंच चंद्रोपि आभ्यां सह इत्थशालयोगं कुर्यात् तर्हि उत्तमोत्तम कंबूल योगो भवति। संतान प्राप्ते प्रश्ने लग्नेश पंचमेशयोः भौम सूर्ययोः एकः स्वग्रही एकश्चो उच्चस्य वर्तते। इमो ग्रहो उत्तमाधिकारिणो स्तः तथा च अनयो इत्थशालयोगोऽपि वर्तते। चंद्रः स्वग्रही भूत्वा उत्तमाधिकारी अस्ति तथा च लग्नेश कार्येशाभ्यां सह इत्थशालयोगः इत्थशालयोगं करोति। अयम् उत्तमोत्तम योगोऽस्ति। अतः उत्तम संतान प्राप्तिर्भविष्यति। उत्तमोत्तम कंबूल माध्यमेन कंबूल योग माध्यमेन। अपरश्च उत्तम मध्यमः कंबूल योगम्। उत्तम अधम मध्यमोत्तम मध्यम मध्य कंबूल योगम्। उत्तमाधमता नीच रिपु गेह स्थितेन चेत् स्वद्रेष्काणांशगश्चंद्र स्वभोच्चस्थित्थशालकृत् मध्यमेत्तममेतश्च पूर्वस्मन्न विशिष्यते स्वरिद्धादिपदस्थेन कंबूलं मध्य मध्यमम्। द्वितीयः उत्तम मध्यमः कंबूल योगः। लग्नेश कार्येषु मध्यमाधिकारिणो भवेताम् चंद्रश्चोत्तमाधिकारी भवेत् तर्हि उत्तम मध्यमः कंबूल योगो भवति। भाग्य सिद्धे प्रश्ने लग्नेशः शुक्रः कर्क राशौ दशसु अंशेषु अर्थात स्वहद्दायाः दशमे भावे वर्तते। भाग्येश बुध मेष राशौ चतुर्दश अंशेषु स्वाध्याया सप्तमे भावे वर्तते। इमो मध्यमाधिकारिणौ स्तः। चंद्रः कर्क राशौ उत्तमाधिकारी भूत्वा अभ्यां ग्रहाभ्यां सह इत्थशाल योगं करोति। अयम् उत्तम मध्यम कंबूल योगो भवति। उत्तम सम योगः लग्नेश कार्येशयोः उत्तम मध्यम अधमो वा योगो न भवेत् तर्हि इमौ समाधिकारिणो भवेत् भवतः। आभ्यां सह चंद्रस्य उत्तमाधिकारो भवेत् तर्हि उत्तम समकंबूल योगो भवति। राज्य लाभ प्रश्ने मिथुन लग्नोऽस्ति। लग्नेश बुध समराशौ वर्तते। दशमेश गुरु समराशौ वर्तते। चंद्रः वृषराशे उत्तमाधिकारी अस्ति। येषां त्रयाणां परस्परम् इत्थशाल योगोऽस्ति। उत्तमाधम कंबूल योगः।
लग्नेश कार्येषु उत्तमाधिकारिणो भवेताम्, चंद्रश्चोत्तमाधिकारी भवेत् तर्हि उत्तमाधम कंबूल योगो भवति। स्त्रीलाभस्य प्रश्ने लग्नेशः शुक्रः नीचराशौ दश अंशेषु वर्तते, सप्तमेशः भौमः कर्कराशौ पंचदश अंशेषु वर्तते, इमौ अधमाधिकारिणौ स्तः। चंद्रः कर्कराशौ द्वादश अंशेषु एव एषां त्रयाणाम् इत्थशाल योगेन उत्तम अधम कंबूल योगो अभवत्। मध्यमोत्तम कंबूल योगः। लग्नेश कार्येषु अधमाधिकारिणौ भवेतां, चंद्रश्च मध्यमाधिकारी भवेत् तर्हि योगोऽयं भवति। स्त्री प्राप्तेः प्रश्ने लग्नेशः शुक्रः स्वग्रही भूत्वा लग्नस्थौ अस्ति, सप्तमेशः भौमः स्वराशौ अष्टाविंशति अंशेषु सप्तमे भावे स्थितोऽस्ति, इमौ उत्तमाधिकारिणौ स्तः। चंद्रः मकर राशौ अष्टाविंशति अंशेषु स्वनवांशे वर्तते, अतः स मध्यमाधिकारी वर्तते, अतः मध्यमोत्तम योगो अभवत्। मध्यम मध्यम कंबूल योगः। लग्नेशः कार्येशः चंद्रश्च मध्यमाधिकारिणो भवन्ति चेत् तर्हि मध्यम मध्यमः कंबूल योगो निर्मितो भवति। अस्मिन् संतान प्रश्ने संतान प्राप्तेः प्रश्ने मिथुन लग्नो वर्तते। लग्नेशः बुधः तुला राशौ अष्ट अंशेषु स्वहद्दायां वर्तते, चंद्रश्च कर्क राशौ तृतीय अंशेषु स्वनवांशे स्वदृष्काणे च वर्तते। येषां त्रयाणां मध्यमाधिकारो वर्तितो वर्तते, अतः अयं मध्यम मध्यमः कंबूल योगो निर्मितो अभवत्। मध्यम समः कंबूल योगः। लग्नेशः कार्येशश्च समाधिकारिणो भवेताम्, चंद्रश्च मध्यमाधिकारी भवेत् तर्हि मध्यम समः कंबूल योगो भवति। अस्मिन् संतान प्राप्ते प्रश्ने लग्नेशः शुक्रः समग्रहस्य हद्दायाम् अस्ति, चंद्रः स्वनवांशे मध्यमः अधिकारी वर्तते। लग्नेशः कार्येशश्च समाधिकारिणौ स्तः, चंद्रः मध्यमः अधिकारी अस्ति, अतोऽयं मध्यम समः कंबूल योगो अभवत्। मध्यमाधम कंबूल योगः। लग्नेश कार्येषु अधमाधिकारिणौ भवेताम्, चंद्रश्च मध्यमाधिकारी भवेत् चेत् तर्हि मध्यमाधम योगः भवति। भाग्य प्रश्ने लग्नेशः भौमः कार्येशः गुरुश्चौभौ नीचराशौ स्वनवांशे स्थितौ स्तः, अतः मध्यमाधमः कंबूल योगो अभवत्। अपरश्च तमोत्तमः कंबूल योगः। चंद्रः समाधिकारी भवेत् तथा च लग्नेश कार्येषु उत्तमाधिकारिणो भवेताम्, तर्हि समोत्तमः कंबूल योगो। अस्मिन् धनलाभ प्रश्ने लग्नेशः भौमः शुक्रः धनेशः भौमश्च स्वराशे उच्चस्थाने स्तः, चंद्रः समः अस्ति, चंद्रः दृष्काणे वर्तते, अतोऽयं समोत्तमः कंबूल योगो भवति। सममध्यमः कंबूल योगः। लग्नेशः कार्येशश्च मध्यमाधिकारिणो भवेतां, चंद्रश्च समाधिकारी भवेत् तर्हि सममध्यमः कंबूल योगो भवति। धनलाभस्य प्रश्ने लग्नेशः शुक्रः कार्येशः भौमः चौभावपि स्वहद्दायां स्तः, तथा च चंद्रः समराशेः दृष्काणे वर्तते, अतः सममध्यमः कंबूल योगो भवति। समसमः कंबूल योगः। लग्नेशः कार्येशः
चंद्रश्च समाधिकारिणः सन्ति अत्र त्रयाणां ग्रहाणां समत्वात् समसमः कंबूलयोगो भवति। उत्तर प्राप्ते समाधमः कंबूलयोगः लग्नेश कार्येषु अधमाधिकारिणो भवेताम् चंद्रश्च समाधिकारी भवेत् तर्हि समाधमः कंबूलयोगो भवति। पुत्र प्राप्तेः प्रश्ने लग्नेश बुध कार्येश शुक्रश्च नीचस्य अधमाधिकारिणौ स्तः तथा च चंद्र समाधिकारी वर्तते अतोऽयं समाधमः कंबूलयोगो अभवत्। अधमोत्तमः कंबूलयोगः चंद्रः अधमाधिकारी भवेत् तथा च लग्नेश कार्येषु अधमाधिकारिणो भवेतां चेत् तर्हि अधमोत्तम कंबूलयोगो भवति। सुख प्राप्ते प्रश्ने लग्नेशः भौमश्चौभौ उत्तमाधिकारिणौ स्तः तथा च चंद्रः नीचस्य अधमाधिकारे अस्ति अतोऽयम् अधमोत्तमः कंबूलयोगो भवति। अधम मध्यमः कंबूलयोगः लग्नेश कार्येषु मध्यमाधिकारिणो भवेतां चंद्रश्च अधमाधिकारी भवेत् तर्हि अधम मध्यमः कंबूलयोगः भवति। पुत्र लाभ प्राप्ते प्रश्ने लग्नेशः बुधः पंचमेश शनिश्चौभौ स्वहद्दायां वर्तेते तथा च मध्यमाधिकारिणौ स्तः चंद्रः नीचस्य अधमाधिकारी वर्तते अतः अधम मध्यमः कंबूलयोगो भवति। अपरश्च अधम समः कंबूलयोगः लग्नेश कार्येषु समाधिकारिणो भवेतां चंद्रश्च अधमाधिकारी भवेत् तर्हि अधम समः कंबूलयोगो भवति। राज्य प्राप्ते प्रश्ने लग्नेश शुक्रः कार्येश शनिश्च समग्रह राशौ समाधिकारे स्तः चंद्रः नीचस्य अधमाधिकारे वर्तते अतः अधम समः कंबूलयोगो भवति। कंबूलयोगः मध्यमाधमः कंबूलयोगः लग्नेशः कार्येशः चंद्रश्च अधमाधिकारिणो भवेयुस्तर्हि अधमाधमयोगो भवति। पुत्र प्राप्ते प्रश्ने धनुलग्नो वर्तते लग्नेशः गुरुः पंचमेश मंगलश्च नीचराशे अधमाधिकारिणौ स्तः तथा च चंद्रोपि नीच स्थाने अधमाधिकारी वर्तते अतः अधमाधम कंबूलयोगो भवति। अत्र अधमोत्तमः संतति प्रश्नः उत्तम मध्यम भाग्य प्रश्नः उत्तम समः राज्य प्रश्नः उत्तम अधमः स्त्री प्रश्नः मध्यम समः पुत्र प्रश्नः मध्यमाधमः भाग्य प्रश्नः समोत्तमः धन प्रश्नः सम मध्यम धन प्रश्नः सम समः धन प्रश्नः समाधमः पुत्र प्रश्नश्च अधमोत्तमः सुख प्रश्न अधम समः सुख प्रश्नः अधम समः राज्य प्रश्नः अधमाधमः प्रश्न पुत्र प्रश्नः। एतदनन्तरं कैरिकम्बूलयोगः आचार्य नीलकंठ मतानुसारेण षोडश योगानां वैविध्यं वैचित्र्यं च विस्तारेण प्रतिपादितं शास्त्रीय आचार्य कक्षाया छात्राणां कृते शोधच्छात्राणां च कृते षोडश योगानान्तर्गत अद्य प्रथम भागे कंबूल योग पर्यंतम
अस्माभिः अत्र अध्यापितं षोडश योगस्य योगानां द्वितीय भागे गैरी कम्बूल योगः, खल्लासर योगः, रब्द योगः, दुफाली कुत्थ योगः, दुत्थोथ तंबीर योगः, तंबीर योगः, कुत्थ योगः, दुर्योगादि विषये, चंद्र बल लक्षणादि विषये अग्रिम भागे वयं द्रक्ष्यामः। जयतु ज्योतिषं, जयतु संस्कृतम्।